गणानाम् त्वा गणपतिगम् हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनशृण्वन्नोतिभिः सेदसादनम् श्रीमहागणपतये नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतोत इषभे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। यात इषः शिवतमा शिवम् बभूवते धनुः। शिवाशरव्या यातवतया नो रुद्रमृडया। याते रुद्रशिवा तनोरघोरापापकाशिनी। तया नस्तनुभाषन्तमया गिरिशन्ताभिजागशीः। यामिषम् गिरिशन्तहस्ते बिभर्ष्यस्तवे। शिवाङ्गिरित्रताङ्कुरमाहिगुंसेः पुरुषम् जगत्। शिवेन वचसा त्वा गिरिशाच्छापदामसि। यथा नः सर्वमिज्जगदयक्ष्मगो समना असत्। अध्यवाचदथ भक्ता प्रथमो देव्याभिषक्। अहेगश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः। असौ यस्ताम्र अरुण उत बभ्रः सुमङ्गलः। ये चेमागो रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशाखम् हेळयेमहे। असौ यो वसपतिनेरग्रीवो विलोहितः। उतैनम् गोपा अदृशन्नदृशन्नदहार्यः। उतैनम् विश्वाभूतानि स दृष्टा मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अथो ये अस्य सत्त्वानो हन्तेभ्यो करम् नमः। प्रमुञ्च धन्वनस्तमुभजोरात्मिजोर्जाम्। याश्च ते हस्त इषवः पराता भगवोमपा। अवतत्यधनस्त्वगम् सहस्राक्षशते शुधे। निषेर्यशल्यानाम् मुखाशुबालः सुमना भव। विज्यन्धनः कपर्दिना विशल्यो बाणवागो उत। अनेशन्नस्येषव आभुरस्य निषङ्गतिः। याते हेतुम् मेढष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा। नमस्ते अस्त्वायुधाय नादताय धृष्णवे। उभाभ्यामुदते नमो बाहुभ्याम् तव धन्वने। परिते धन्वनो हेतुरस्मान् वृणत्तु विश्वतः। अथो य इषदस्तभारे अस्मन्निधेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्धकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्वे दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः। तत्पिञ्जराय त्विषेमते पथीनाम् पतये नमो नमो बभ्रशाय विव्याधनेन्नानाम् पतये नमो नमः। हरिकेशायोपवीतिने पुष्टानाम् पतये नमो नमो भवश्च हेत्यै जगताम् पतये नमो नमः। रुद्रायातताविने क्षेत्राणाम् पतये नमो नमः। स्तोतायाहन्ताय वनानाम् पतये नमो नमः। रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमो। मन्त्रिणे वाणजाय कक्षाणाम् पतये नमो नमः। भवन्तये वारिवस्कृतायोषधीनाम् पतये नमो नमः। उच्चेभ्योषाय क्रन्दयते पत्नीनाम् पतये नमो नमः। नवीताय धावते सत्त्वनाम् पतये नमः। नमः सहमानाय निव्याधिन आव्याधिनीनाम् पतये नमो नमः। ककुभाय निषङ्गिणे स्तेनानाम् पतये नमो नमः। विषङ्गण इषुधमते तस्कराणाम् पतये नमो नमः। वञ्चते परिवञ्चते स्तायोनाम् पतये नमो नमः।
विचेरवे परिचरायारण्यानाम् पतये नमो नमस्पृथाविभ्यो जिघागंसध्योमुष्णताम् पतये नमो नमः असिमध्यो नक्तञ्जलभ्यः प्रकृन्दानाम् पतये नमो नम उष्णीषणे गिरिजराय कुलञ्जानाम् पतये नमो नमः